Chapter 3, Sloka 7. Yastvindriyani manasa, yastvindriyani manasa, yastvindriyani manasa, niyam yarabaterjuna, niyam yarabaterjuna, niyam yarabaterjuna, yastvindriyani manasa, niyam yarabaterjuna, yastvindriyani manasa, niyam yarabaterjuna, यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन, यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन, यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन। कर्मेन्द्रियै कर्मयोगं, कर्मेन्द्रियै कर्मयोगं, कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते, असक्तः स विशिष्यते, असक्तः स विशिष्यते। कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते, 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 कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन, कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते। Please like and share this video, because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.